In the last class, Gata Pathe, we studied this. Mama Nama, Bhavataha Nama, Eshaha, Esha, Etat, Saha, Sa, Tat, Kaha, Ka, Kim, Aham, Bhavan, Tvam, Bhavati, Tvam, Am, Na, Atra, Tatra, Kutra, Sarvatra, Anyatra, Saha, Tasya, Saha Balakaha, Tasya Nama, Tasya Nama Rameshaha, Eshaha, Etasya, Kaha, Kasya, Sa Balika, Tasyaha Nama Uma, Esha, Etasyaha, Kasyaha, Tat Phalam, Tasya Nama Amram, Tat Tasya, Etat Etasya, Kim Kasya, Ramaha Ramasya, Lata Latayaha, Nadi Nadyaha, Phalam Phalasya. Okay, so these we covered in the last class. Astu? Agre. Pathati. Balakaha pathati. Balakaha pathati. Chhatra likhati. Chhatra likhati. Balika pibati. Balika pibati. Balakaha क्रीडति. बालकः क्रीडति. छात्रः गच्छति. छात्रः गच्छति. छात्रा आगच्छति. छात्रा आगच्छति. रमेशः खादति. रमेशः खादति. हरीशः उत्तिष्ठति. हरीशः उत्तिष्ठति. हरीशः उपविशति. हरीशः उपविशति. अध्यापकः वदति. अध्यापकः वदति. बालकः गच्छति. एषः गच्छति. सः गच्छति. कः गच्छति? भवान् गच्छति. बालिका गच्छति. एषा गच्छति. सा गच्छति. का गच्छति? भवती गच्छति. एतत् यानम्. एतत् गच्छति. तत् गच्छति. किं गच्छति? सर्वत्र. बालकः पठति. बालिका पठति. एतत् पठति. एवं बालकः लिखति. एषः लिखति. सः लिखति. क्रीडति. वदति. खादति. उत्तिष्ठति. अहं गच्छामि. बालकः गच्छति. अहं गच्छामि. सः पठति. अहं पठामि. सः लिखति. अहं लिखामि. बालकः क्रीडति. अहं क्रीडामि. सः वदति. अहं वदामि. सः खादति. अहं खादामि. सः उत्तिष्ठति. अहं उत्तिष्ठामि. अहम्
आमि, गच्छामि, पठामि, लिखामि, क्रीडामि, वदामि, खादामि, उत्तिष्ठामि। गच्छतु आज्ञा, भवान् गच्छतु, बालकः गच्छतु, एषः गच्छतु, सः गच्छतु। आज्ञा विधिः। पठतु, भवान् पठतु, भवान् लिखतु, भवान् क्रीडतु, भवान् वदतु, खादतु, उत्तिष्ठतु, उपविशतु। आज्ञा। गच्छतु, पठतु, लिखतु, पठति, पठतु, लिखति, लिखतु, गच्छति, गच्छतु, क्रीडति, क्रीडतु। अस्तु अत्र ओके। Now there are some famous dhatus which we generally use. So there are 36 dhatus. Aham patami. So okay. Atra gacchati, pathati, patati, क्रीडति, वदति, पिबति। लिखति, नयति, पश्यति, पृच्छति, भवति, मिलति, मित्रं मिलति, त्यजति, खादति, जानाति, सः जानाति, करोति, सः करोति, ददाति, प्रेषयति, पत्रं प्रेषयति, प्रक्षालयति, वस्त्रं प्रक्षालयति, उत्तिष्ठति, उपविशति, स्थापयति, स्मरति, आगच्छति, अस्ति, सूचयति, इच्छति, स्वीकरोति, गृह्णाति, गृह्णाति, रोदिति, बालकः रोदिति, शक्नोति, आनयति, क्रीणाति, निन्दति, आह्वयति। Same gacchatu is ajna. So we did these two columns. Idanim bhavantah vakyam vadantu. Only two words. Balakah gacchati. Then use aham. Aham gacchami. Then saha gacchatu. Use any kriya padas. You can use any. And make 3 sentences. Gacchati, gacchami, gacchatu. Like this. Astu? Satish, arambham karotu. Any kriya pada you can use. Dhanyavadaha. Aham likhami. Bhavan likhatu. Saha likhati. Balakah likhati. Uttam. Balakah likhati. Aham likhami. Bhavan likhatu. Uttam. Kuntal ji. Kuntal Ghosh. Nasti. Chetana ji. Aham pritchami, bhavan pritchatu, saha pritchati. Uttam. Saha pritchati, aham pritchami, bhavan pritchatu. Aham kridami. Balakah kridati. Bhavan kridatu. Uttamam. Kiran Kumar. Aham pashyami. Saha pashyati. Bhavan pashyatu. Pashyatu. Uttamam. Chandramouli. Saha janati. Aham janami. Janati. Saha janati. Aham janati. Tvam janatu.
अहं जानामि, त्वं जानातु, दीर्घ। ओ जानातु, ओके, जानातु। उत्तमं। सूर्याजी। बालकः क्रीडति, अहं क्रीडामि, बालकः वदतु। उत्तमं, बालकः वदतु। कुमार जी, अनम्यूट। वदतु। अहं करोमि, मनः करोति, कृष्णा करोतु। उत्तमं। पवन, अनम्यूट। अहं पश्यामि, सः पश्यति, भवान् पश्यतु। उत्तमं। पुष्पा जी, अनम्यूट। अहं प्रेषयामि, त्वं प्रेषयतु, भवान् प्रेषयति। भवान् प्रेषयति। उत्तमं। अन्यः कोऽपि अस्ति वा? अन्यः कोऽपि अस्ति चेत् वक्तुं शक्नोति। अहं ददामि, त्वं ददातु, भवान् ददातु, भवान् ददातु, बालकः ददति, बालकः ददाति। ददाति। उत्तमं। बालकः ददाति, अहं ददामि, भवान् ददातु। उत्तमम्। अन्यः कोऽपि अस्ति? प्रह्लादः। प्रह्लादः। अस्तु। त्वम् इदानीं मास्तु। I have not used त्वं here. त्वं मास्तु, अग्रे वदामि। अस्तु। So that Kriyapada chart that is available in the Google Drive. So the link is available on that Moodle site. So you can access the Kriyapada Koshtaka. Okay. Gacchatu, pathatu, likhatu, kridatu, vadatu, khadatu, uttishtatu. एकः श्लोकः अत्र क्रियापदम् अस्ति दहति। चिन्तायाश्च चितायाश्च बिन्दुमात्रं विशेषता चिता दहति निर्जीवं चिन्ता दहति जीवनं चिता दहति चिन्ता दहति सः करोति एषः पठति चिता दहति चिन्ता दहति चिता चिता अत्र अस्ति चिता चिता निर्जीवं दहति जीवः नास्ति दहति निर्जीवं दहति चिन्ता चिन्ता जीवनं दहति चिता निर्जीवं दहति चिन्ता जीवनं दहति दहति अग्निः दहति चिता दहति चिन्ता दहति चिन्तायाः चितायाः बिन्दुमात्रं विशेषता लेखने लेखने बिन्दुमात्रं बिन्दुमात्रं विशेषता चिन्ता चिता लेखने बिन्दुमात्रं विशेषता किन्तु अन्य विशेषता अस्ति चिता निर्जीवं दहति चिन्ता
जीवनं दहति इति अन्यः विशेषः। लेखने बिन्दुमात्रं, वस्तुतः महान् विशेषः अस्ति। अस्तु, चिन्तायाश्च चितायाश्च बिन्दुमात्रं विशेषता. Sir, is there some slesha in this shloka? No, that I don't want to discuss. Okay. Because just I want to teach the language. Chita dahati nirjeevam, chinta dahati jeevanam. So that you can assume whatever is there. Okay, if you understand the meaning, that is enough. That's my goal. Astu. Okay. Katha vadami शृण्वन्तु. एकः काकः अस्ति. तस्य पिपासा भवति. पिपासा, काकः अस्ति, तस्य पिपासा भवति. सः काकः सर्वत्र पश्यति, जलं नास्ति. अत्र पश्यति, तत्र पश्यति, कुत्रापि जलं नास्ति. तदा तत्र एकः घटः अस्ति. काकः गच्छति, एकः घटः अस्ति. घटे किंचित जलम अस्ति. घटे जलम अस्ति, किंचित जलम अस्ति. काकः जलं पश्यति, आनंदम् अनुभवति. किंतु किंचित जलम अस्ति. किं करोमि, अहं किं करोमि इति चिन्तयति. अत्र तत्र पश्यति. पाषाणखण्डम् अस्ति. काकः किं करोति, पाषाणखण्डम् आनयति, स्थापयति. काकः पाषाणखण्डम् आनयति, घटः अस्ति, स्थापयति. पाषाणखण्डम् आनयति, पुनः स्थापयति. तदा किं भवति, जलम् उपरि आगच्छति. जलम् उपरि आगच्छति. जलम् उपरि आगच्छति. काकः जलं पिबति. आनन्दम् अनुभवति. काकः गच्छति. अस्तु. अग्रे चषकः, चषकाः, चषकः, चषकाः. घटः, घटाः, घटः, घटाः. अश्वः, अश्वाः, अश्वाः. गजः, गजाः, गजाः. वृक्षः, वृक्षाः. मयूरः, मयूराः. शुनकः, शुनकाः. गोलदीपः, गोलदीपाः. तालः, तालाः. सुधाखण्डः, सुधाखण्डाः. दण्डदीपः, दण्डदीपाः. युवकः, युवकाः. सैनिकः, सैनिकाः. चालकः,
चालकाः पर्वतः पर्वताः वृक्षः वृक्षाः मृगः पवन अनम्यूट मृगाः उत्तमं सर्पः चंद्रमौळि सर्पाः सिंहः प्रहलाद सिंहाः उत्तमं नरः किरण कुमार नराः वानरः सुरभि वानराः उत्तमं मृगः मृगाः सर्पः सर्पाः सिंहः सिंहाः नरः नराः वानरः वानराः बालकः बालकाः छात्रः छात्राः माला माला मालाः माला मालाः पत्रिका पत्रिकाः पत्रिका पत्रिकाः पेटिका पेटिकाः पेटिका पेटिकाः शाटिका शाटिकाः मापिका मापिका मापिकाः कुञ्चिका कुञ्चिकाः कुञ्चिका कुञ्चिकाः द्विचक्रिका द्विचक्रिकाः महिला महिलाः कथा कथाः सेविका सेविकाः भाषा भाषाः सभा सभाः वैद्या सतीश जी वैद्याः वाटिका पुष्पा जी अनम्यूट no no just no it is mute asti इदानीं वाटिकाः उत्तमं वाटिका वाटिकाः पाकशाला सूर्यजी पाकशालाः उत्तमं शाखा कुमारजी अनम्यूट शाखाः शाखा शाखाः उत्तमं अम्बा किरण कुमार अम्बाः उत्तमं वैद्या वैद्याः वाटिका वाटिकाः पाकशाला पाकशालाः शाखा शाखाः अम्बा अम्बाः अंकनी अंकनी अंकन्यः अंकनी अंकन्यः घटी घट्यः घटी घट्यः कर्तरी कर्तर्यः कर्तरी कर्तर्यः लेखनी लेखन्यः लेखनी लेखन्यः द्रोणी द्रोण्यः द्रोणी द्रोण्यः कूपी कूप्यः पुनः पूरणी पुनः पूरण्यः सहोदरी सहोदर्यः भगिनी भगिन्यः लेखनी लेखन्यः द्रोणी द्रोण्यः कर्तरी कर्तर्यः कूपी
सूर्य जी कूप्यः उत्तमं घटी सुरभि घट्यः उत्तमं दूरवाणी चंद्रमौळि दूरवाण्यः नदी कुंतल नास्ति प्रहलाद नदी नद्यः हाँ नदी नद्यः नद्यः हाँ सूची पवन अनम्यूट सूच्यः उत्तमं कूपी कूप्यः घटी घट्यः दूरवाणी दूरवाण्यः नदी नद्यः सूची सूच्यः पर्णं पर्णं पर्णानि पर्णं पर्णानि व्यजनं व्यजनानि व्यजनं व्यजनानि सस्यं सस्यानि सस्यं सस्यानि युतकं युतकानि युतकं युतकानि विमानं विमानानि विमानानि पुष्पं पुष्पाणि पुष्पं पुष्पाणि पुस्तकं पुस्तकानि छत्रं छत्राणि गृहं गृहाणि फलं फलानि उपनेत्रम् उपनेत्राणि फलं फलानि पत्रं पत्राणि पात्रं पात्राणि नगरं नगराणि वस्त्रं वस्त्राणि वनं सतीश वनानि उत्तमं वनं वनानि वाहनं पुष्पाजी वाहनानि उत्तमं वाहनानि विमानं कुमार जी विमानानि उत्तमं विमानं विमानानि कार्यं किरण कुमार कार्याणि उत्तमं कार्याणि शिबिरं सूर्याजी शिबिराणि हाँ शिबिराणि this is a general rule. If there is a ra then you have to say na. If there is no ra then it is na. Karyani shibirani because there is ra. It's a ra sound. Karyani shibirani vimanani vahanani vanani ra patrani ra patrani ra nagarani atrapi ra vastrani Sir, just a doubt about phalam this. phalani. Sir, there's a doubt about this. Sir, sometimes they say samuhurtani, like that they say, na? Samuhurtani. Muhurtani. Like that. Muhurtani. So see, if you go to Sanskrit grammar, there are many rules. There are more than 20 rules regarding where we have to do natva and where we should not do na. Okay, okay. Okay, so because there are, this is a main topic in Sanskrit grammar, natva, but I am not discussing that. Thank you. Because if you want, once you enter into grammar, then there will be many discussions. Yes, very complicated. Yes, Thanks. very complicated. More than 4,000 rules are there. So I'm not entering into that. Correct. Your question is good. Thank you. Okay. Later I can answer. After the class, if you mail me, I will answer. Sure, sir. Thanks. हाँ, इदानीं
पृच्छामि वदन्तु आकाशः पुष्पाजी हाँ हाँ अनन्तरं वदतु कुमार्जी आकाशाः उत्तमम् आकाशः आकाशाः मण्डपः पुष्पाजी मण्टपाः उत्तमं मण्डपः मण्डपाः आसन्दः किरण कुमार आसन्दाः उत्तमम् आसन्दः आसन्दाः कण्डोलः पवन कण्डोलाः उत्तमं मापिका सुरभि मापिकाः उत्तमं सूचना सतीश सूचनाः पेटिका चंद्रमौळि पेटिकाः शाटिका सूर्याजी शाटिकाः उत्तमं वीथी सुरभि वीथ्याः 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 वीथ्यः वीथ्याः वीथ्यः दूरवाणी चंद्रमौळि दूरवाणी दूरवाण्यः दूरवाण्यः दूरवाणी दूरवाण्यः अंगुली सूर्याजी अङ्गुल्यः अङ्गुल्यः उत्तमम् अंगुली अंगुल्यः यन्त्रं किरण कुमार यन्त्राणि उत्तमं यन्त्रं यन्त्राणि राज्यं कुमारजी राज्यानि राज्यानि उत्तमं गीतं Sir, just a clarification here, please. So is it Rajyani or is it Rajyani? It is Rajyani. Rajyani. Don't ask why. No, I'm not asking. Yeah. Okay, correct. Rajyani. Geetam Pushpaji. गीतानि उत्तमं गीतं गीतानि नाटकं सतीशजी नाटकानि उत्तमं नाटकं नाटकानि अस्तु आकाशः आकाशाः मण्डपः मण्डपाः मापिका मापिकाः सूचना सूचनाः वीथी वीथ्यः दूरवाणी दूरवाण्यः अंगुली अंगुल्यः यन्त्रं यन्त्राणि राज्यं राज्यानि गीतं गीतानि नाटकं नाटकानि हरि ओम् कण्डोलः किमस्ति कण्डोलः I think it's a bag इति चिन्तयामि small bag कण्डोलः that we can check later कोऽपि द्रष्टुं शक्नोति there is a Sanskrit English or English Sanskrit dictionary online dictionary is there so you can search Sanskrit words in if you want meaning in Sanskrit you can search or even from The English to basket. Sanskrit Sanskrit to English It seems it's like a basket. basket correct अस्तु see अह वृक्षः वृक्षाः सुधाखण्डः सुधाखण्डाः बालिका बालिकाः लता लताः माला मालाः पेटिका पेटिकाः मापिका मापिकाः नदी
नद्यः गौरी गौर्यः घटी घट्यः लेखनी लेखन्यः अंकनी अंकन्यः फलं फलानि धनं धनानि गृहं गृहाणि वनं वनानि शरीरं शरीराणि। अस्तु। अन्यः श्लोकः हृष्यत्येको मणिं लब्ध्वा हृष्यति हृष्यति हर्षः हृष्यति हर्ष संतोष हृष्यत्येको मणिं लब्ध्वा कुप्यत्येको ह्यलाभतः कुप्यति एकः हि अलाभतः कुप्यत्येको ह्यलाभतः कुप्यति कोप कुप्यति कुप्यति कुप्यत्येको ह्यलाभतः पश्यत्येव विरक्तोऽत्र पश्यति एव विरक्तः अत्र पश्यत्येव विरक्तोऽत्र न हृष्यति न कुप्यति न हृष्यति न कुप्यति। मणिं मणिः अत्र अस्ति मणिः मणिं लब्ध्वा प्राप्नोति मणिः अस्ति मणिं प्राप्नोति लब्ध्वा एकः हृष्यति कश्चन आनन्दम् अनुभवति ओ मणिः अस्ति सुन्दरमस्ति इति एकः आनन्दम् अनुभवति हृष्यति हर्षं संतोषम् अनुभवति लब्ध्वा हृष्यति अलाभतः अलाभतः मणिः नास्ति मणिः न लभ्यते अलाभ मणिः नास्ति अतः कुप्यति कोपं प्राप्नोति अलाभतः एकः कुप्यति अत्र विरक्तः विरक्तः यस्य इच्छा नास्ति अत्र सन्यासी विरक्तः विरक्तः अत्र पश्यति न हृष्यति न कुप्यति कोपम् अपि न प्राप्नोति हर्षम् आनन्दम् अपि न प्राप्नोति विरक्तः पश्यति न हृष्यति न कुप्यति। अस्तु हृष्यत्येको मणिं लब्ध्वा कुप्यत्येको ह्यलाभतः पश्यत्येव विरक्तोऽत्र न हृष्यति न कुप्यति। अस्तु अत्र सम्भाषणमस्ति अहं पठामि शृण्वन्तु पठामि शृण्वन्तु। एतानि पदानि अत्र सन्ति विशेषेण आवश्यकं मास्तु पर्याप्तं धन्यवादः स्वागतं प्रयोगः अस्ति पश्यन्तु अहं पठामि। आचार्यः पुनः छात्रः सम्भाषणम् आचार्यः नमो नमः अद्य गीता पठनम् आवश्यकं किम् गीता भगवद्गीता अद्य गीता पठनम् गीता पठनम् आवश्यकं किम् अशोकः आम् आवश्यकम् निश्चयेन आवश्यकम् आचार्य गीता पठनार्थं किं किम् आवश्यकम् गीता पठनार्थं किं किम् आवश्यकम् आचार्यः
गीता पुस्तकम् आवश्यकम् गीता पठनार्थं गीता पुस्तकम् आवश्यकम् अनिलः लिपिज्ञानम् आवश्यकं किम् लिपिज्ञानम् आवश्यकं किम् आचार्यः आम् लिपिज्ञानम् आवश्यकम् अशोकः कृष्णफलकम् आवश्यकं किम् कृष्णफलकम् कृष्ण ब्लैक फलक बोर्ड कृष्णफलकम् कृष्णफलकम् आवश्यकं किम् आचार्यः कृष्णफलकं मास्तु कृष्णफलकं मास्तु प्रकाशः मम उच्चारणदोषः अस्ति भवतः साहाय्यम् आवश्यकम् आचार्य भवतः साहाय्यम् आवश्यकम् आचार्य आचार्यः भयं मास्तु अहं साहाय्यं करोमि भयं मास्तु अहं साहाय्यं करोमि प्रकाशः श्लोकानां कंठस्थीकरणम् आवश्यकं किम् आचार्यः मास्तु प्रतिदिनं पारायणं पर्याप्तं पारायणं पठति पुनः पुनः पठति पारायणं प्रतिदिनं पारायणं पर्याप्तं तेन स्वयमेव श्लोकाः कंठस्थाः भवन्ति तेन स्वयमेव श्लोकाः कंठस्थाः भवन्ति भवतः गीतापुस्तकम् आवश्यकं किम् प्रकाशः मम मास्तु गोविन्दस्य आवश्यकम् मम गृहे व्याख्यानसहितं पुस्तकम् अस्ति आनयामि किम् आचार्यः मास्तु मूलमात्रं पर्याप्तं मूल व्याख्यानसहितं मास्तु मूलमात्रं श्लोकः अस्ति व्याख्यानं नास्ति मूलमात्रं पर्याप्तं प्रकाशः अस्तु आचार्य धन्यवादः आचार्य स्वागतम् सुलभमस्ति अवगच्छन्ति if you can understand then you know Sanskrit. Sir, I just have a question. Can mastu be replaced by na? Okay. Mastu See, I will read the sentence. Aham patami. See, mama uchcharana doshah asti. Bhavatah sahayyam avashyakam acharya. Acharyah. Bhayam mastu. Bhayam na. There is a kinchit kastana bhedah asti. Bhayam na. न भयं भयं मास्तु कृष्णफलकं न कृष्णफलकं मास्तु न मीन्स नो तादेव कृष्णफलकं न कृष्णफलकं मास्तु भयं मास्तु कश्चन भेदः अस्ति यदा इतोपि प्रयोगं पश्यामः तदा ज्ञायते मास्तु आनयामि किं मास्तु न उत्तरं न भवति मास्तु आनयामि किं मास्तु ततः परं मास्तु न आनयतु आनयामि किं मास्तु न आनयतु ओके कश्चन भेदः अस्ति सो जस्ट यू हैव टू अंडरस्टैंड इफ यू कैन okay, it is like saying amam illai in Tamil, something like that. Yes. Amam illai, yeah. So, na mastu. Okay, astu. आवश्यकं मास्तु विरुद्धमस्ति आवश्यकं मास्तु पर्याप्तं धन्यवादः स्वागतम् संख्या एकं द्वे त्रीणि चत्वारि पञ्च
पञ्च षट् षट् सप्त सप्त अष्ट अष्ट नव नव दश दश विंशतिः विंशतिः त्रिंशत् त्रिंशत् चत्वारिंशत् चत्वारिंशत् पञ्चाशत् पञ्चाशत् षष्टिः षष्टिः सप्ततिः सप्ततिः अशीतिः अशीतिः नवतिः नवतिः शतं शतं वदामि आरम्भतः एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश विंशतिः त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टिः सप्ततिः अशीतिः नवतिः शतं कोऽपि वदति सतीश जी एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश विंशतिः त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टिः षष्टिः सप्ततिः अशीतिः नवतिः शतम् उत्तमम् अन्यः कोऽपि एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश विंशतिः त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टिः सप्ततिः अशीतिः नवति शतं नवतिः शतम् उत्तमम् अन्यः कोऽपि प्रयत्नं करोति कः कुमार वदामि वदतु एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश विंशतिः त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टिः सप्ततिः अशीतिः नवतिः शतं पुष्पाजी एकं द्वे त्रीणि चत्वारि पञ्च षट् सप्त अष्ट नव दश विंशतिः त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टिः सप्ततिः अशीतिः नवतिः शतम् उत्तमम् अन्यः कोऽपि प्रयत्नं करोति एकं त्रीणि चत्वारि पञ्च षट् सप्त नव दश विंशतिः त्रिंशत् चत्वारिंशत् पञ्चाशत् षष्टिः सप्ततिः अशीतिः
नवतिः शतम् उत्तमम्। अस्तु, अन्ये कुर्वन्तु कण्ठस्थीकरणं। कोऽपि अस्ति वा इदानीम्? अन्यथा अनन्तरं कुर्वन्तु। अस्तु, समयः पञ्चवादनं। पञ्चवादनं, षड्वादनं। षड्वादनं, सौण्ड् म्यूट् कुर्वन्तु, कस्यापि शब्दः अस्ति। षड्वादनं, सप्तवादनं। सप्तवादनं, अष्टवादनं, नववादनं, दशवादनं। वादनं, सपाद। सपाद षड्वादनं। सपाद। सपाद षड्वादनं। सपाद अष्टवादनं। सपाद अष्टवादनं। सपाद नववादनं। सपाद नववादनं। सपाद दशवादनं। सपाद दशवादनं। सपाद सार्ध। सार्ध अर्ध। अर्ध सार्ध। सार्ध। सार्ध पञ्चवादनं। सार्ध पञ्चवादनं। सार्ध षड्वादनं। सार्ध षड्वादनं। सार्ध कः समयः कः भवति? चन्द्रमौळि। सार्ध सप्तवादनम्। उत्तमं, सार्ध सप्तवादनं। कः समयः सुरभि? सार्ध अष्टवादनम्। उत्तमं, सार्ध अष्टवादनं। कः समयः कुमार्जी? सार्ध अन्म्यूट्। सार्ध नववादनम्। उत्तमं, सार्ध नववादनं। कः समयः प्रह्लाद अस्ति वा? पवन। सार्ध दशवादनम्। उत्तमं, सार्ध दशवादनं। सार्ध। पादोन। पाद ऊन लेस्। पादोन। पादोन पञ्चवादनं। पाद ऊन पञ्चवादनं। पादोन पञ्चवादनं। कः समयः किरण कुमार? पादोन सप्तवादनम्। उत्तमं, पादोन सप्तवादनं। कः समयः सतीश? पादोन दशवादनम्। पादोन नववादनं। नववादनं। पाद ऊन नववादनं। अस्तु, सपाद सार्ध पादोन। सपाद सार्ध पादोन। अस्तु, अग्रे सः चषकः। सः चषकः। ते चषकाः। सः ते बालकः बालकाः। सः ते। सः चषकः। ते चषकाः। एषः। एषः घटः। एते घटाः। एषः
एते एषः घटः एते घटाः सः गजः ते गजाः सः गजः ते गजाः सः ते एषः गजः एते गजाः एषः गजः एते गजाः सः कः सः अश्वः सः अश्वः ते के कः के सः ते सः कः सः अश्वः ते के ते अश्वाः ते अश्वाः एषः कः एषः वृक्षः एषः कः एषः वृक्षः एते के चंद्रमौळि एते के एते वृक्षाः उत्तमम् एते वृक्षाः सः कः सः शुनकः सः शुनकः ते के सूर्याजी ते शुनकाः उत्तमम् ते शुनकाः एषः कः एषः गोलदीपः एषः गोलदीपः एते के पुष्पाजी एते गोलदीपाः उत्तमम् एते गोलदीपाः सः कः सः मयूरः ते के कुमार जी अनम्यूट ते मयूराः उत्तमम् ते मयूराः एषः कः एषः तालः एते के सुरभि एते तालाः उत्तमम् एते तालाः सः कः सः सुधाखण्डः सः सुधाखण्डः एते ते के पवन ते सुधाखण्डाः उत्तमम् ते सुधाखण्डाः एषः कः एषः दण्डदीपः एते के किरण कुमार एते दण्डदीपाः उत्तमम् एते दण्डदीपाः सः ते एषः एते कः के सा सा माला सा माला ताः मालाः सा ताः सा माला ताः मालाः एषा पत्रिका एताः पत्रिकाः एताः एषा एताः एताः पत्रिकाः सा का सा पेटिका सा का सा पेटिका ताः काः ताः काः ताः पेटिकाः ताः पेटिकाः एषा का एषा शाटिका एषा शाटिका एताः काः सतीश एताः काः एताः शाटिकाः उत्तमम् एताः शाटिकाः सा सा का सा
मापिका सा मापिका ताः काः प्रहलाद ताः मापिकाः उत्तमं ताः मापिकाः एषा का एषा कुञ्चिका एषा कुञ्चिका एताः काः सूर्यजी एताः कुञ्जिकाः उत्तमम् एताः कुञ्चिकाः सा का सा द्विचक्रिका सा द्विचक्रिका ताः काः पुष्पाजी साः द्विचक्रिकाः उत्तमं ताः द्विचक्रिकाः एषा का एषा अङ्कनी एषा अङ्कनी एताः काः सुरभि एताः अङ्कन्याः उत्तमम् एताः अङ्कन्यः एताः अङ्कन्यः सा का सा घटी सा घटी ताः काः कुमारजी एताः घट्यः ताः घट्यः उत्तमं ताः घट्यः एषा का एषा कर्तरी एताः काः पवन एताः कर्तर्यः उत्तमम् एताः कर्तर्यः सा का सा लेखनी सा लेखनी ताः काः कुन्तलजी कुन्तलजी ताः काः नास्ति अन्यः किरणकुमार ताः लेखन्यः अस्तु ताः लेखन्यः ताः लेखन्यः एषा का एषा द्रोणी एताः काः किरणकुमार एताः द्रोण्यः उत्तमम् एताः द्रोण्यः सा का सा अङ्कनी सा अङ्कनी ताः काः सतीश ताः अङ्कन्यः उत्तमं ताः अङ्कन्यः ताः अङ्कन्यः एषा का एषा कूपी एषा कूपी एताः काः प्रहलाद पुष्पाजी एताः काः अनम्यूट एताः कूप्यः उत्तमम् एताः कूप्यः एताः कूप्यः सा ताः एषा एताः का काः तत् तत् पर्णं तानि पर्णानि तानि पर्णानि एतत् व्यजनम् एतानि व्यजनानि एतत् व्यजनम् एतानि व्यजनानि एतत् एतानि तत् तानि तत् किं तत् सस्यं किं तत् किं तत् सस्यं तानि कानि तानि सस्यानि किं कानि तत् किं तत् सस्यं तानि कानि तानि सस्यानि एतत् किं
एतत् युतकम् एतानि कानि चंद्रमौळि अनम्यूट एतानि युतकानि उत्तमम् एतानि युतकानि तत् किं तत् विमानम् तानि कानि सूर्यजी तानि विमानानि उत्तमम् तानि विमानानि Sir, one question here. हाँ Can we also, instead of Vimanam, can we also say Vayuyanam? शक्यते Okay. वायुयानं can use एतत् किम् एतत् पुष्पम् एतानि कानि पुष्पादि एतत् पुष्पाणि एतानि पुष्पाणि उत्तमम् एतानि पुष्पाणि तत् किं तत् पुस्तकम् तानि कानि किरण कुमार तानि पुस्तकानि उत्तमम् तानि पुस्तकानि एतत् किम् एतत् छत्रम् एतानि कानि सुरभि एतानि छत्राणि उत्तमम् एतानि छत्राणि एतानि छत्राणि तत् किं तत् गृहम् तानि कानि पवन तानि गृहाणि उत्तमम् तानि गृहाणि एतत् किम् एतत् फलम् एतानि कानि सतीश एतानि फलानि उत्तमम् एतानि फलानि तत् किम् तत् उपनेत्रम् तानि कानि सूर्यजी तानि उपनेत्राणि उत्तमम् तानि उपनेत्राणि एतत् किम् एतत् करवस्त्रम् एतानि कानि कुमारजी एतानि करवस्त्राणि उत्तमम् एतानि करवस्त्राणि तत् तानि एतत् एतानि किं कानि सः देशः ते इदानीं द्वयमपि वदन्तु 2 sentences सः ते सतीश जी ते देशाः सः देशः ते देशाः अग्रे सुरभि ते तालाः जस्ट मिनिट इदं वदतु दिस् वन् ते प्रदेशाः 2 sentences सः प्रदेशः ते प्रदेशाः प्रदेशः ते प्रदेशाः उत्तमम् अग्रे सूर्यजी तालः सः तालः ते तालाः उत्तमम् सः तालः ते तालाः पवन आश्रमः सः आश्रमः ते आश्रमाः उत्तमम् सः आश्रमः ते आश्रमाः छात्रा कुमार जी सा छात्रा ताः छात्राः उत्तमम् सा छात्रा ताः छात्राः माला किरण कुमार सा माला ताः मालाः उत्तमम् सा माला ताः मालाः गुलिका चंद्रमौळि
सा गुलिका ताः गुलिकाः उत्तमं संदंशिका पुष्पाजी सा संदंशिका ताः संदंशिकाः उत्तमं सर अर्थं किं सन्दंशिका that we can search later पश्यन्तु because there are online dictionaries now Sanskrit English Sanskrit everything is possible इदानीम् अत्र sorry to interrupt sir. Sir, there is a lot of background noise. Can everyone put that on mute, please? Yeah. So unmute kurvantu when just while answering you can unmute, otherwise you can mute your microphone. Astu. So meghah kim vaktayam Pavanji. Which one we can use? Meghah. Pavan. I didn't get you, sir. Megha. Which one you can use anyone? Saha Megha. Uttam. Saha Meghah. Meghah. Saha Meghah. Mahila. Kumarji. सा महिला उत्तम सा महिला नौका चंद्रमौली सा नौका उत्तम सा नौका गौरी किरण कुमार सा गौरी उत्तम सा गौरी प्रदर्शिनी पुष्पाजी सा प्रदर्शिनी पत्रम सुरभि तत् पत्रम वनम सूर्यजी तत् वनम बालकः सतीश सः बालकः सः बालकः उत्तमम् पुनः सा ताः तत् तानि सुरभि आरम्भं करोतु म्यूट् कुर्वन्तु जस्ट सम बैकग्राउंड नॉइस यस सुरभि सा राज्ञी ताः राज्ञः देवी सूर्यजी सा देवी ताः देव्यः उत्तम वीथी कुमार जी अनम्यूट सा वीथी ताः वीथ्यः उत्तम सा वीथी ताः वीथ्यः राजधानी किरण कुमार सा राजधानी ताः राजधान्यः उत्तम सा राजधानी ताः राजधान्यः पुस्तकं चंद्रमौळि तत् पुस्तकं तानि पुस्तकानि उत्तम छत्रं सतीश तत् छत्रं तानि छत्राणि उत्तम तच्छत्रं तानि छत्राणि मुखं पुष्पाजी तत् मुखं तानि मुखानि उत्तमं चक्रं पवन तत् चक्रं तानि चक्राणि तानि चक्राणि र अस्ति चक्राणि उत्तमम् सः ते एषः एते कः के ता ताः एषा एताः का काः तत् तानि एतत् एतानि किं कानि भवान् भवन्तः भवान् भवन्तः भवान् अध्यापकः भवन्तः अध्यापकाः भवान् अध्यापकः भवन्तः अध्यापकाः
भवान् चालकः पुष्पाजी भवन्तः चालकाः उत्तमं भवान् चालकः भवन्तः चालकाः भवान् पाचकः सूर्याजी भवन्तः पाचकाः उत्तमं भवान् वैद्यः किरण कुमार भवन्तः वैद्याः उत्तमं भवन्तः वैद्याः भवान् वेणुवादकः सुरभि भवन्तः वेणुवादकाः उत्तमं भवन्तः वेणुवादकाः भवान् देशभक्तः कुमारजी भवन्तः देशभक्ताः उत्तमं भवान् लेखकः पवन भवन्तः लेखकाः उत्तमं भवन्तः लेखकाः त्वं यूयं त्वम् अध्यापकः यूयम् अध्यापकाः त्वं चालकः यूयं चालकाः त्वं पाचकः यूयं पाचकाः त्वं यूयं भवती भवत्यः भवती भवत्यः भवती अध्यापिका भवत्यः अध्यापिकाः भवती अध्यापिका भवत्यः भवत्यः अध्यापिकाः भवती चालिका सतीश जी भवत्यः चालिकाः उत्तमं भवत्यः चालिकाः भवती पाचिका Kumarji will need to unmute himself. Sorry, mute himself. भवती पाचिका पवन भवत्यः पाचिकाः भवत्यः पाचिकाः भवती वैद्या किरण कुमार भवत्यः वैद्यः भवत्यः वैद्याः उत्तमं भवत्यः वैद्याः भवती वैद्या भवत्यः वैद्याः भवती वेणुवादिका कुमार जी भवत्यः वेणुवादिकाः उत्तमं भवत्यः वेणुवादिकाः भवती देशभक्ता सुरभि भवत्यः देशभक्ताः उत्तमं भवत्यः देशभक्ताः भवती लेखिका सूर्याजी भवत्यः लेखिकाः भवत्यः लेखिकाः भवती भवत्यः त्वं यूयं समानं त्वम् अध्यापिका यूयम् अध्यापिकाः त्वं चालिका यूयं चालिकाः त्वं पाचिका यूयं पाचिकाः त्वं वैद्याः समानवरु त्वं पाचकः त्वं पाचिका यूयं पाचकाः यूयं पाचिकाः समानं रूपम् अहं वयम् अहं वयम् अहम् अध्यापिका वयम् अध्यापिकाः वयम् अध्यापिकाः अहं चालकः चंद्रमौळि अहं चालकः वयं चालकाः उत्तमं वयं चालकाः अहं पाचिका सूर्याजी वयं पाचिकाः उत्तमं वयं पाचिकाः अहं वैद्यः सुरभि वयं वैद्याः उत्तमं वयं वैद्याः अहं वेणुवादिका पवन वयं वेणुवादिकाः
उत्तमं वयं वेणुवादिकाः अहं देशभक्तः पुष्पाजी वयं देशभक्ताः उत्तमं वयं देशभक्ताः अहं लेखिका सतीश वयं लेखिकाः उत्तमं वयं लेखिकाः अहं वयं सः ते सा ताः तत् तानि भवान् भवन्तः भवती भवत्यः अहं वयं एकां कथां वदामि एकः भिक्षुकः अस्ति एकः भिक्षुकः सः किं करोति भिक्षाम् अटति भवती भिक्षां देहि इति वदति भिक्षां स्वीकरोति गृहं गच्छति तत्र नाणकं प्राप्यते नाणकम् अत्र घटी अस्ति घटः अत्र घटः अस्ति घटे नाणकं स्थापयति घटे नाणकं स्थापयति घटः पूर्णं भवति नाणकं स्थापयति घटः प्रतिदिनं करोति प्रतिदिनं नाणकम् आनयति घटे स्थापयति पुनः गच्छति पुनः आनयति एवं घटः पूर्णं भवति सः चिन्तयति अहं काशी यात्रां करोमि काशीं गच्छामि इति चिन्तयति अतः सः काशी गच्छति तत्र गंगा नदी अस्ति गंगा नदी अत्र अस्ति सः चिन्तयति अहं स्नानं करोमि गंगा नदी अस्ति अत्र स्नानं करोमि इति भिक्षुकः चिन्तयति तस्य हस्ते घटः अस्ति घटे नाणकानि सन्ति एकः एव अस्ति किं करोमि उपरि स्थापयामि चेत् कोऽपि नयति अतः किं करोमि इति चिन्तयति सः किं करोति सिकताः सन्ति तस्य अन्तः घटं स्थापयति पूरयति अन्तः घटं स्थापयति सिकताः पूरयति तस्य उपरि किं करोति सः शिवलिङ्गं निर्माति अन्तः घटः अस्ति उपरि शिवलिङ्गं निर्माति स्नानं करोति अन्यः एकः आगच्छति सः आगच्छति पश्यति एकः स्नानं करोति शिवलिङ्गम् एकम् अस्ति एकः स्नानं करोति एकं शिवलिङ्गम् अस्ति सः चिन्तयति स्नानं यः करोति सः शिवलिङ्गं करोति यः स्नानं करोति सः शिवलिङ्गं करोति इति एषः चिन्तयति एषः किं करोति एकं शिवलिङ्गं करोति गत्वा स्नानं करोति अन्यः एकः आगच्छति पश्यति अत्र शिवलिङ्गद्वयमस्ति जनद्वयं स्नानं करोति अतः सः किं करोति सः अपि आगत्य पुनः एकं शिवलिङ्गं करोति स्नानं करोति एवं किं भवति अत्र गंगा नदी अस्ति तीरे शिवलिङ्गानि सन्ति एकैकः आगच्छति शिवलिङ्गं करोति स्नानं करोति शिवलिङ्गं करोति स्नानं करोति इदानीं भिक्षुकः स्नानं कृत्वा आगच्छति पश्यति सर्वत्र शिवलिङ्गानि सन्ति
तस्य न सः न जानाति कुत्र अस्ति तस्य घटः इति। अत्र शिवलिङ्गानि सन्ति, घटः कुत्र अस्ति सः न जानाति। आगत्य पश्यति शिवलिङ्गान्येव सर्वत्र, घटः कुत्र अस्ति इति न ज्ञायते, तस्य धनं सर्वं नष्टम्। एकः श्लोकः, स भिक्षुकः वदति, नष्टं मे ताम्रभाजनं, भाजनं पात्रं, मे मम मम ताम्रपात्रं नष्टं। कुत्र कथं नष्टं? गंगा सैकतलिङ्गेन, गंगा नदी, सैकत सिकत सिकत सैंड सैकत सिकत निर्मित लिंगम, तेन मे मम ताम्रभाजनं ताम्रपात्रं नष्टं। किमर्थं नष्टं? सः कारणं ददाति। किं कारणं? गतानुगतिको लोकः न लोकः पारमार्थिकः। जनाः किं कुर्वन्ति? एकः करोति अन्ये कुर्वन्ति, कोऽपि न चिन्तयति किमर्थं सः करोति इति, कोऽपि न चिन्तयति। अन्यः करोति अतः अहं करोमि इति जनाः चिन्तयन्ति। अन्यः गच्छति अहं गच्छामि इति चिन्तयन्ति। कोऽपि किमर्थं जनाः गच्छन्ति इति कोऽपि न चिन्तयति। गत अनुगतिक, गतानुगतिकः लोकः न लोकः पारमार्थिकः। गंगा सैकतलिङ्गेन नष्टं मे ताम्रभाजनम्। गतानुगतिको लोकः न लोकः पारमार्थिकः। गंगा सैकतलिङ्गेन नष्टं मे ताम्रभाजनम्। अस्तु? So you may not get the meaning of each and every word, but the general meaning. See, we have to understand the Sanskrit itself, not by translations. Therefore, I am not translating any words here. Gata anugatikaha lokaha, na lokaha janaha, na lokaha paramarthikaha. Vastutah kim iti kopi na chintayati. Ganga saikata lingena me mama tamra bhajanam tamra patram nashtam. Iti shlokasya artha.